नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। जम्मूकाश्मीर राज्ये उधम्पूर् देशे सुरक्षासेनाः भीकरैः साकं संघर्षः सञ्जातः इति ज्ञायते। संघर्षस्य पश्चात् जैशे मुहम्मद् भीकराः एव इति स्थिरीकृतः अस्ति। भीकरसङ्घटनायाः त्रीणि अङ्गानि उधम्पूर् ग्रामे आगतवन्तः इति अभिज्ञाय सेनान्यः तेषां गूढस्थानम् अन्विष्यन् तान् परिवृताः च। एतत्समये भीकरवादिनः नालिकाशस्त्रेण सुरक्षासेनां प्रति आक्रमणं चक्रुः। वर्धितसेनाङ्गान् संघर्षदेशे विन्यस्य भीकरवादिनां सुरक्षारीत्याः पिहिताश्च। तमिळ् चलच्चित्रमेखलायाः प्रमुखनटस्य रजनीकान्त् महोदयस्य 75तमं जन्मदिनं शुक्रवारे समुचितरीत्या आराधकाः आघोषितवन्तः। गुरुवारे एव आचारक्रियाः आरभन्त। मथुरादेशे रजनीकान्त् महोदयस्य क्षेत्रं निर्माय विख्यातः कार्तिक् नाम भक्तोत्तमः रजनीकान्त् महोदयस्य रूपमातृकायां 1.5 पादं दीर्घयुक्तं 3 किलो भारयुक्तं च अपूपं केक् छित्त्वा आचारस्य प्रारम्भं कृतवान्। भक्ताः रजनीकान्तस्य विग्रहे किरीटं धारयित्वा क्षीरचन्दनादिना अभिषेकं च कृतवन्तः। धन्यवादः।